पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं दधाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। हरिः ओम् श्री गुरुभ्यो नमः। महावाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्म व्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्चिदं भ्रमापहम् विराजमानदेशिकं भजेह राममद्वयम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् बिभेद च पुनस्तालान् सप्तैकेन महेषुणा गिरिं रसातलं चैवं जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः सह महाकपिः किष्किन्धं रामसहितो जगाम च गुहां तदा ततो गर्जरधरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदा तारां सुग्रीवेण समागतः निजगान च तत्रैनं चरणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत्। श्री गुरुभ्यो नमः। समाप्तं महोदय। उत्तमं, महान् सन्तोषः। इदानीम् अहं शेर् करोमि। नमः सर्वेभ्यः। गतश्लोके अत्र सिंहः किञ्चित् हसित्वा सः उक्तवान् इति वयं दृष्टवन्तः। केन कारणेन सः हसितवान् इत्युक्ते दिलीपः उक्तवान् मम शरीरं भवान् स्वीकरोतु, धेनुं त्यजतु इति उक्तवान्। एक बार्टर् एक्स्चेञ्ज् इति सः प्रार्थितवान्। तद् श्रुत्वा सिंहः किञ्चित् हसितवान्। अनन्तरं सः उवाच इति एव अत्र श्लोकस्य अन्तः। अनन्तरं सिंहेन किम् उक्तम् इति अस्मिन् श्लोके वयं पठामः। एकं श्लोकं पठामि। एकातपत्रं जगतः प्रभुत्वं नवं वयकान्तमिदं वपुश्च अल्पस्य हेतोर्बहुघातुमिच्छन् विचारमूढ प्रतिभासि मे त्वम्। पुनः एकवारं पठामि। एकातपत्रं जगतः प्रभुत्वं नवं वयकान्तमिदं वपुश्च अल्पस्य हेतोर्बहुघातुमिच्छन् विचारमूढ प्रतिभासि मे त्वम्। संधि विच्छेदं कुर्मः। एकादपत्रं समस्तपदम् एकादपत्रं जगतः प्रभुत्वं नवं वयः कान्तम् इदं वपुः च अल्पस्य हेतोः बहु हातुम् इच्छन्
विचारमूढः समस्तपदं प्रतिभासि मे त्वम्। अत्र सन्धिविषये पश्यामः चेत् एकातपत्रं समस्तपदम् अत्र एक आतप एकात पत्रम् इति अभवत्। अत्र सवर्णदीर्घसन्धिः अस्ति एक आत एकात। अनन्तरम् एकादपत्रं जगत तत्र अनुस्वारसन्धिः अस्ति। अनन्तरं जगतप्रभुत्वम् अत्र उपद्मानीयः यद्यपि विसर्गः अत्र लिखितः अस्ति तथापि तस्य उच्चारणम् उपद्मानीयः। अनन्तरं प्रभुत्वम् अनुस्वारसन्धिः नवम् अनुस्वारसन्धिः वयःकान्तमितम् अत्र जिह्वामूलीयः अत्र विसर्गः विसर्गस्य उच्चारणं जिह्वामूलीय उच्चारणं भवति वयःकान्तमिदम्। अनन्तरम् इदं वपुश्च पुनः अत्र अनुस्वारसन्धि वपुः च अत्र विसर्गस्य स्थाने सकारादेशः पुनः सकारस्य शकारः क्षुत्वं जातं परे चकारः अस्ति इति कारणात् तत्रापि विसर्गसन्धिः। अल्पस्य हेतोः बहु हेतोः अत्र विसर्गस्य स्थाने रेपः आदेशः आतुमिच्छन् विचारमूढः प्रतिभासि पुनः अत्र मूढः प्रतिभासि अत्र विसर्गस्य उच्चारणम् उपद्मानीयः मे त्वम्। अस्तु अस्मिन् श्लोके कविः किं वर्णयति इति वयं पश्यामः। इदानीं सिंहः वदति तस्य वचनं श्रुत्वा कस्य दिलीपस्य वचनं श्रुत्वा दिलीपः किम् उक्तवान् धेनुं त्यजतु मम शरीरं खादतु इति उक्तवान्। तदेव तस्य सारांशः। तद् श्रुत्वा इदानीं प्रत्युत्तरं वदति कः सिंहः दिलीपं प्रति वदति भवतः एकादपत्रम् अस्ति। एकादपत्रम् इत्युक्ते भवान् केवलं राजा न भवान् महाराजः चक्रवर्ती। भवतः एकादपत्रम् इत्युक्ते सावरेन्टी अस्ति। अनन्तरं प्रभुत्वम् अस्ति भवान् प्रभुः कारणं भवान् महाराजः। तदपि जगतः एकादपत्रं केवलम् एक लघु प्रदेशस्य इति न पूर्ण जगत् भवतः एकादपत्रे अस्ति भवतः सावरेन्टी मध्ये अस्ति तादृशः भवान्। अनन्तरं नवं वयः भवतः वयः अपि अधिकं नास्ति भवान् ज्येष्ठः न यौवनम् अस्ति। अनन्तरं वपुः च कान्तम् इदं वपुः भवतः वपुः शरीरं सुन्दरमस्ति कान्तं तादृशः अस्ति भवान्। तादृशः भवान् अल्पस्य हेतोः बहु हातुम् इच्छति। अत्र किमर्थं भवान् भवतः शरीरम् अनन्तरम् अन्य एक धेनोः शरीरस्य परिवर्तनं। धेनुः एक साधारण प्राणी अल्पजन्तुः भवान् तु चक्रवर्ती। अतः एतद् विचारमूढः भवान् इति वदति भवान् मूर्खः। यत् युक्तं भवति तादृश क्रिया अक्रिया विषये भवतः विचारः सम्यक् नास्ति। बार्टर् एक्स्चेञ्ज् इत्युक्ते किमपि समानविषये भवति चेत् तद् उत्तमं विचारमूढः। अतः भवान् प्रतिभासि भासि भाति अहं चिन्तयामि भवान् विचारमूढः। कारणं किं सामान्य धेनोः कृते भवान् स्वस्य शरीरं दातुम् इच्छति एक्स्चेञ्ज् कर्तुम् इच्छति नष्टं कर्तुम् इच्छति। भवान् अपि बहु ज्येष्ठः इदानीं भवतः जीवने कष्टमस्ति तादृशस्थितिमध्ये अस्ति वा न भवान् चक्रवर्ती।
अतः भवतः यौवनमस्ति सर्वं नष्टं भवति। अतः भवान् विचारमूढः इति सिंहः दिलीपं वदति। अस्तु, इदानीं वयम् अत्र अन्वयं पश्यामः। एकादपत्रम्, एकादपत्रम् इत्युक्ते आतपत्रम् इत्युक्ते छत्रं, छत्रम् एकछत्रमध्ये तद् सर्वं तस्य अधिकारे भवति इति एकादपत्रं। सावरेण्टि आङ्ग्लभाषायां वदामः चेत् सावरेण्टि, एकादपत्रं जगतः प्रभुत्वं नवं वयः इदं कान्तं वपुः च तव अस्ति इत्येवं सति भवान् बहु अल्पस्य हेतोः हातुम् इच्छन् त्वं मे विचारमूढः प्रतिभासि। प्रतिपदार्थः त्वं प्रतिभासि, दृश्यसे, प्रतिभासि लट् मध्यमपुरुष एकवचनं, त्वं प्रतिभासि, दृश्यसे। प्रति बा धातु लट् लकारः मध्यमपुरुष एकवचनं, प्रति एक उपसर्गः। मे मम विचारमूढः कार्य अकार्य ज्ञानहीनः इति अर्थे भवति विचारमूढः। मूर्खः विवेकरहितः। इच्छन् वाञ्छन्, इच्छन् एक शत्रन्तपदम्, इच्छत् प्रातिपदिकम्, इष्यु धातोः शत्रुरूपम् इच्छत्। हातुम् इति त्यक्तुम्। प्रभुत्वम् इत्युक्ते स्वामित्वं, लॉर्डशिप। प्रभोः भावः प्रभुत्वं, प्रभु तद्धित वयं दृष्टवन्तः। प्रभुत्वं त्व इति एक तद्धित प्रत्ययः, तद् नपुंसकलिङ्गे भवति। प्रभुत्वं जगतः लोकस्य आतपत्रम् इत्युक्ते छत्रम्। आतपात् त्रायते इति आतपत्रम्। आतप इत्युक्ते वेयल्, सन्लैट्। आतपात् त्रायते इति आतपत्रं, छत्रम्। अत्र एकादपत्रम् इत्युक्ते सर्वम् एकछत्र मध्ये भवति इति सार्वभौमत्वं। संस्कृते वदामः चेत् सार्वभौमत्वम्, आङ्ग्लभाषायां वदामः चेत् सावरेण्टि। नवं वयः यौवनं, वपुः इत्युक्ते शरीरं, कान्तम् अत्र कान्तिः, कान्तं सुन्दरं, बहु अधिकम्, अल्पस्य हेतोः लघुकारणेन। हेतुः इत्युक्ते कारणम्, अल्पस्य हेतोः लघुकारणेन। अस्तु, इदानीं कृपया पुस्तकम् उद्घाटयन्तु। पुस्तके 50 आङ्ग्लपुस्तके 150 पेज्। अत्र तात्पर्यं लिखितमस्ति, अहं पठामि। हे राजन्, त्वं विचारं कर्तुम् असमर्थः, मूढः इव आचरसि, यतोहि त्वं लघुभूतायाः धेनोः कारणात् आत्मनः शरीरं, राज्यं, सम्पत्, प्रभुत्वम् इत्यादिकं सर्वं त्यक्तुम् इच्छसि किल। त्वम् अस्ति इति कारणात् इच्छसि किल। अतः त्वं मूढः इति मे मतिः, मम मतिः। मूर्खः इति मम मतिः। अत्र किमपि सन्देहः अस्ति वा? कविः अत्र किं वदति इति? एतदेव वदति, भवान् एक धेनोः कारणात् स्वस्य शरीरं त्यक्तुम् इच्छति, तस्मिन् विषये भवतः चिन्तनं सम्यक् नास्ति। कारणम् एक सामान्य एक धेनुः, एक प्राणी, तन्निमित्तं भवान् तु चक्रवर्ती, सामान्यः न, सर्वं भवान् त्यक्तुम् इच्छति इति कारणात् अहं चिन्तयामि भवान् मूर्खः, विचारमूढः
इति सिंहः दिलीपं वदति। अग्रिमश्लोकेपि अग्रे वदति, अस्मिन् श्लोके यावत् सिंहः वदति। अत्र किमपि सन्देहः अस्ति वा? नो चेत् वयम् अन्वयरचनां कुर्मः। यत्र क्रियापदं नास्ति चेत् अस्माभिः अत्र पूरणीयं। तस्य नाम अध्याहृतम् इति वदामः। अत्र अस्ति इति अध्याहृत एक क्रियापदम् अस्ति। किम् अस्ति? प्रभुत्वम् अस्ति। कीदृशं प्रभुत्वम्? एकादपत्रं प्रभुत्वं। कस्य प्रभुत्वं? जगतः प्रभुत्वं, लोकस्य प्रभुत्वं। पुनः किम् अस्ति? वयः अस्ति। कीदृशं वयः? नवं वयः। पुनः किम् अस्ति? वपुः अस्ति। वपुः इत्युक्ते शरीरं। वपुः अस्ति। कीदृशं वपुः? इदं वपुः। इदं शब्दः। अयं बालकः, इयं बालिका, इदं शरीरं। वपुः नपुंसकलिङ्गे कारणात् इदं वपुः अस्ति। अनन्तरं पुनः कीदृशं? कान्तं वपुः अस्ति। अनन्तरम् अन्य एक क्रियापदम् अस्ति अत्र, प्रतिभासि। प्रतिभासि मध्यमपुरुषः। त्वं प्रतिभासि। कः प्रतिभासि? त्वं प्रतिभासि। कीदृशः प्रतिभासि? प्रतिभासि इत्युक्ते दृश्यते। कीदृशः इत्युक्ते विचारमूढः इति प्रतिभासि। अनन्तरं कस्मै प्रतिभासि? मे। मम। कथं भूतः त्वम्? इच्छन्। किं कर्तुम् इच्छन्? हातुम् इच्छन्, त्यक्तुम् इच्छन्। किं हातुम् इच्छन्? बहु हातुम् इच्छन्। कस्य हेतोः? अल्पस्य धेनोः हेतोः बहु हातुम् इच्छन् इति अत्र अन्वयरचना भवति। अतः अन्वयरचना कारणात् कृत्वा वयम् एक अन्वयवाक्यम्, अन्वय इत्युक्ते एकवाक्यरीत्या पुनः रीअरेञ्ज्मेण्ट्, पदानां नूतनरीत्या स्थापनं, तद् वयं कृतवन्तः। एतत् कथं साध्यं जातम् इत्युक्ते तेन कारणेन एव। कस्य कारणेन? अत्र अन्वयरचना कारणेन, अन्वयक्रमकारणेन एक क्रियापदं स्वीकृत्य पुनः पुनः विभिन्न प्रश्नानि पृष्ट्वा अनन्तरं तस्य उत्तरं प्राप्य वयम् एकवाक्यं रचयामः। तस्य नाम एव अन्वयः। अत्र यस्य कस्यापि किमपि सन्देहः अस्ति वा? सन्देहः नास्ति कृपया वदतु भगिनि। तत्र कथं भूतः त्वम् इच्छन् इति शत्रु उत्तरं दत्तम् अस्ति किल? तत्र कथं भूतः अथवा कीदृशः भवान्? न भवान् कीदृशः इति कारणं एतत् दिलीपस्य एव विशेषणम्, इच्छन्। कीदृशः भवान् तदेव इच्छन् भवान्। तदपि शुद्धमेव। तदेव शुद्धमेव। ईदृशमेव प्रश्नः प्रष्टव्यः इति नास्ति। भिन्नभिन्नरीत्या वयं प्रश्नं प्रष्टुं शक्नुमः। अस्माकं लक्ष्यं किम्? एतद् यथा वयं वाक्यं रचयामः तादृशवाक्यरचनार्थं योग्यरीत्या अस्माकं पद्धत्या प्रश्नान् पृष्ट्वा वयम् उत्तरं प्राप्य एतद् लेखितुं शक्नुमः। कारणम् अत्र श्लोके छन्दः अस्ति इति कारणात् पदानि इतस्ततः भवन्ति, वाक्यरीत्या तत्र पदानि न भवन्ति। अतः सामान्यतया अस्माकं तस्य अर्थ अवगमने कष्टं भवति। कविः भवति चेत् तस्य तु किमपि कष्टं नास्ति, वयं तु सामान्याः किल। अतः अस्माकम् ईदृशं बुद्धिः कीदृशं कार्यं करोति, एकवाक्यम् अस्ति चेत् वयम् अर्थम् अवगन्तुं शक्नुमः। अतः वाक्यरीत्या पुनर्निर्माणमेव अन्वयः।
तन्निमित्तम् एक उपायः एव एतद् अन्वयरचना एक उपायः प्रथमम् एक क्रियापदस्य चयनं करोतु पुनः अत्र कः वदति अथवा कं वदति कीदृशः कः कीदृशः कं सर्वं केन कस्मै कदा भिन्नभिन्नरीत्या प्रश्नान् पृष्ट्वा वयम् उत्तरं प्राप्य अनन्तरम् अत्र वाक्यरीत्या रचयामः स्पष्टम् अनन्तरं कुत्रचित् क्रियापदं न भवति सामान्यतया भूधातोः क्रियापदम् अत्र सर्वदा न भवति अतः तद् वयम् अध्यागतं अस्ति सामान्यतया अस्ति कुत्रचित् भवति कुत्रचित् न भवति चेत् वयमेव अत्र स्थापयामः अस्तु अस्तु महोदय अनन्तरं यदा उत्तमपुरुषस्य अथवा मध्यमपुरुषस्य क्रियापदम् अस्ति चेत् तत्र पुनः कर्ता अत्र निर्दिष्टः एव अतः केवलं प्रथमपुरुषे एव कर्ता कः इति प्रष्टव्यम् इति भवति मध्यमपुरुषे एकवचने त्वम् एव एकमेव पदं भवितुम् अर्हति अन्य किमपि पदं भवितुं न अर्हति तादृशमेव मध्यम उत्तमपुरुषे एकवचने अहम् इति एव भवितुम् अर्हति अनन्तरं बहुवचने वयम् इति एव पदं भवितुम् अर्हति अन्य किमपि पदं न भवति अतः अत्र नवरूपाणि सन्ति नवसु केवलं कर्ता कः इति अपेक्षा भवति किन्तु मध्यमपुरुषः भवतु अथवा उत्तमपुरुषः भवतु अत्र अन्य अपेक्षा एव नास्ति अतः तत्र कर्तृपदं न आवश्यकमेव कदाचित् भवति कदाचित् न भवति चेत् वयम् अध्यागतरीत्या अत्र लिखामः स्पष्टं गच्छसि इत्युक्ते त्वमेव भवितुम् अर्हति गच्छामि इत्युक्ते तत्र अहम् इति एकपदमेव भवितुम् अर्हति गच्छामः इत्युक्ते वयम् इति एव एकपदं भवितुम् अर्हति अन्य किमपि पदं भवितुं न अर्हति किन्तु गच्छति इत्युक्ते एक पूर्ण लोकः तत्र तिष्ठति रामः गच्छति कृष्णः गच्छति माता गच्छति पिता गच्छति पुत्रः गच्छति पौत्रः गच्छति सः गच्छति सा गच्छति अतः तत्र अपेक्षा भवति कर्ता कः इति मध्यमपुरुषे उत्तमपुरुषे अपेक्षा एव न भवति अस्तु अत्र किमपि सन्देहः अस्ति वा अन्वयरचना मध्ये किन्तु यदा वयं प्रश्नं पृच्छामः तदा एतद् अत्र पदं कीदृशम् अस्ति इति दृष्ट्वा वयं पृच्छामः अत्र स्त्रीलिङ्गपदम् अस्ति चेत् अत्र कम् इति न पृच्छामः काम् इति पृच्छामः अनन्तरम् अत्र स्त्रीलिङ्गपदम् अस्ति चेत् कस्य इति पृच्छामः पुल्लिङ्गे भवति चेत् कस्मै इति पृच्छामः तादृशं वयं योग्यप्रश्नं पृच्छामः अनन्तरं समयः इत्युक्ते कदा इति पृच्छामः कथम् इति पृच्छामः केन इति अनन्तरम् अत्र स्त्रीलिङ्गपदम् अस्ति चेत् कस्य इति पृच्छामः पुल्लिङ्गे भवति चेत् कस्मै इति पृच्छामः तादृशं वयं योग्यप्रश्नं पृच्छामः अनन्तरं समयः इत्युक्ते कदा इति पृच्छामः कथम् इति पृच्छामः केन इति पृच्छामः अथवा कया स्त्रीलिङ्गे भवति कया इति पृच्छामः तादृशं वयं प्रश्नं यदा वयं कुर्मः किञ्चित् व्याकरणज्ञानम् अस्ति इति कारणात् उत्तरं यदा मिलति तदा प्रश्नः अपि भवतु अस्ति वा अस्तु इदानीं वयं किं कुर्मः पदविश्लेषणम् एकैकपदस्य तदपि अस्माकं पद्धतिः यदा श्लोकपठनं भवति चेत् किं करणीयं प्रथमं सन्धिविच्छेदः करणीयः कृत्वा पदविभागः इति पृथक् वयं स्थापयामः तदनन्तरं अत्र एकैकपदस्य कः अर्थः इति वयं पश्यामः प्रतिपदार्थः तदनन्तरम् अन्वयरचनां कृत्वा वाक्यरीत्या तद् लिखामः पुनः लेखनं समानपदानि भवन्ति अतः किमपि अध्याकृतपदानि अपि भवन्ति तदेव अन्वयः तदनन्तरम् एकैकपदस्य विश्लेषणम् इति पदस्य परिचयः अपि करणीयः तदपि करणीयं तदनन्तरं तात्पर्यं यद्यपि प्रतिपदार्थः भवति तदापि पूर्णश्लोके कविः किं वक्तुम् इच्छति तद् अत्र तात्पर्यम् इति वदामः तदपि आवश्यकम् एतत् सर्वं यदा किमपि श्लोकं वयं स्वीकुर्मः चेत्
ईदृश अंशानां विषये अस्माकं श्रद्धा भवतु, तदा एव सम्यक् वयम् अवगन्तुं शक्नुमः। तदनन्तरम् अग्रे एतदपि भवति, अत्र कीदृशछन्दः अस्ति, कीदृश अलङ्कारः अस्ति, सर्वमपि भवति। अस्तु, इदानीम् एकादपत्रम्, एकादपत्र शब्दः नपुंसकलिङ्गशब्दः, अकारान्तः नपुंसकलिङ्गशब्दः, प्रथमा विभक्ति एकवचनम्। अनन्तरं जगतः, जगत् शब्दः, तकारान्तः जगत् शब्दः नपुंसकलिङ्गः, षष्ठी एकवचनम्। प्रभुत्वं, प्रभुत्वमपि नपुंसकलिङ्गः, अकारान्तः नपुंसकलिङ्गशब्दः, प्रभुत्वशब्दः, प्रथमा विभक्ति एकवचनम्। अनन्तरं नवम्, अकारान्तः नपुंसकलिङ्गः नवशब्दः, प्रथमा विभक्ति एकवचनम्। वनं, वन एव वनं भवति, तादृशं नव एव नवं भवति, नपुंसकलिङ्ग प्रातिपदिकम्। अनन्तरं वयः, वयस् प्रातिपदिकं, सकारान्तः वयस् शब्दः, नपुंसकलिङ्गः, प्रथमा विभक्ति एकवचनम्। कान्तम्, इदं शरीरं वपुः कान्तं, वपुः तस्य विशेषणं, वपुः नपुंसकलिङ्गपदम् इति कारणात् कान्तम् अपि नपुंसकलिङ्गपदम्। अकारान्तः नपुंसकलिङ्गः कान्तशब्दः, प्रथमा विभक्ति एकवचनम्। अनन्तरम् इदम्, इदं मकारान्तः, मकारान्तः इदं शब्दः नपुंसकलिङ्गं, प्रथमा विभक्ति एकवचनम्। वपुः, वपुः वपुस् शब्दः, सकारान्तः वपुस् शब्दः नपुंसकलिङ्गः, प्रथमा विभक्ति एकवचनम्। च अव्ययम्। अल्पस्य, अकारान्तः पुल्लिङ्गः, अल्पशब्दः, अल्पस्य, षष्ठी एकवचनम्। केतोः, केतु प्रातिपदिकम्, उकारान्तः पुल्लिङ्गः हेतुशब्दः, षष्ठी विभक्ति एकवचनम्। बहु, उकारान्तः नपुंसकलिङ्गः बहुशब्दः, द्वितीया विभक्ति एकवचनम्। नपुंसकलिङ्गे बहु, प्रथमा विभक्ति मध्ये भी बहु भवति, अनन्तरं द्वितीया विभक्ति मध्ये भी बहु भवति, बहु बहूनि। अस्तु, अनन्तरं बहु हातुं, तुमन्तम्, अतः अव्ययम्। हातुं, हा धातुः, तुमुन् प्रत्ययः, हातुं, त्यक्तुम् इति अर्थे। अनन्तरं इच्छन्, इच्छत् प्रातिपदिकं, तकारान्तः इच्छत् शब्दः, पुल्लिङ्गः, प्रथमा विभक्ति एकवचनम्। विचारमूढः, अकारान्तः पुल्लिङ्गः विचारमूढशब्दः, प्रथमा विभक्ति एकवचनम्। प्रतिभासि, प्रति उपसर्ग, प्रति प्लस बा, बा धातुः, लट्, मध्यमपुरुष एकवचनम्। भाति भासि, प्रतिभाति प्रतिभासि, त्वं प्रतिभासि। अनन्तरं मे, अस्मत् शब्दः, दकारान्तः अस्मत् शब्दः, त्रिषु लिङ्गेषु समानः, षष्ठी विभक्ति एकवचनम्। अनन्तरं त्वं युष्मद् शब्दः, दकारान्तः युष्मत् शब्दः, त्रिषु लिङ्गेषु समानं, प्रथमा विभक्ति एकवचनम्। अत्र किमपि सन्देहः अस्ति वा?
सन्धि अस्ति चेत् कृपया पृच्छतु। परीक्षायां धन्यवादः। शार्ट् फार्म् मध्ये लेखितुं शक्यते वा अथवा पूर्वतया लेखनीयं वा? कस्य विषये? न पदविवरणं अकारान्तः इति वयं वदामि किल, तदेव लेखनीयं वा अथवा अ इति डाट् इति शार्ट् फार्म् दत्तम् अस्ति किल पुस्तकं मध्ये, तद्रीत्या लेखितुं शक्यते वा महोदय? लेखितुं शक्यते, किन्तु सामान्यतया आ का इ सर्वम् अस्माकं कृते, अतः अकारान्त कियत् समयः गच्छति? 5 सेकेण्ड्स्। आ स्थाने अकारान्त पू डाट् लि लिखति चेत् पुल्लिङ्गे अवगच्छन्ति, स्त्री लिखति चेत् स्त्रीलिङ्गे अवगच्छन्ति, किन्तु आ इ मध्ये अस्माकं ज्ञानार्थमेव एतद् अकारान्त तकारान्त इकारान्त उकारान्त तदेव सामान्यतया नाम उकारान्त अन्ते भवति इति अकार अनन्तरम् अन्ते भवति इति कारणेन तत्र अकारान्त इति भवति। किन्तु आ इति लिखति चेत् तत्र अङ्काः मिलन्ति एव, न मिलति इति न, किन्तु वयम् एतत् बहु सुलभं भवति अकारान्त इति लेखितुं। नो चेत् लिखतु, दोषाय नास्ति, कारणं पुस्तके दत्तमस्ति, अतः किमपि कष्टं न भवति। अन्य किमपि सन्धिः अस्ति वा? धन्यवादः। उत्तमम्। इदानीं समासविषये पश्यामः। समासः एकादपत्रम् आतपात् त्रायते इति आतपत्रम् उपपदसमासः। तेन कारणेन उपपदसमासः इति वदामः। अत्र त्रायते इति क्रियापदमस्ति, विग्रहवाक्ये क्रियापदं भवति चेत् उपपदसमासः इति वयं निश्चयेन स्वीकर्तुं शक्नुमः। अनन्तरम् आतपत्रं वयं प्राप्तवन्तः, आतपात् त्रायते इति आतपत्रम् उपपदसमासः। अनन्तरम् आतपत्रम् अस्ति, अनन्तरं तद् नपुंसकलिङ्गे अस्ति, अतः एकम् आतपत्रम् एकादपत्रं। किन्तु एकादपत्रम् अत्र बहुव्रीहि, केवलम् अत्र छत्रविषये न भवति, एतद् सावरेण्टि विषये गच्छति एक क्षेत्रस्य, अतः तत्र बहुव्रीहि। एतद् आतपत्रमध्ये अर्थः तिष्ठति वा? न तिष्ठति, पत्रमध्ये न तिष्ठति। छत्रम् इति आतपत्रम् इत्युक्ते छत्रं, छत्रं मध्ये अत्र तिष्ठति वा? न, अर्थः अन्यत्र गच्छति। कुत्र गच्छति? सावरेण्टि इति अर्थे गच्छति, अतः बहुव्रीहि। एकम् आतपत्रं यस्य तत् इति लेखनीयं, तद् नपुंसकलिङ्गे इति कारणात् यस्य तत्। स्पष्टम्? एकादपत्रम्। विचारमूढः மகோதயா, புக்ல வந்து யஸ்மின் தத்துன்னு கொடுத்திருக்கேன். ஏகம் அர்த்தபத்திரம் யஸ்மின் தத் भवतु। अत्र अहं किमर्थं यस्य तत् लिखितवान् इत्युक्ते अत्र एतत् दिलीपस्य एकादपत्रविषये वदति इति कारणात् यस्य तत् इति अहं लिखितवान्, तदपि शुद्धमेव। अनन्तरं यस्मिन् तत् अपि शुद्धमेव, कारणम् एकादपत्रम् अत्र एकक्षेत्रस्य विषये वदति, मण्डलस्य विषये वदति। केवलम् एक राजा इत्युक्ते एकः लघुप्रदेशः भवति, महाराजः इत्युक्ते बहु राजानाम् एक आधिपत्यम् अस्ति इति कारणात्। अतः विग्रहवाक्यं वयं कथम् अत्र अर्थम् अवगच्छामः तद् अनुसृत्य विग्रहवाक्यं भवति। अतः केवलम् एक विग्रहवाक्यम् इति न भवति, अत्र अस्माकं चिन्तनम् अनुसृत्य वयं समर्थनं कर्तुं शक्यते चेत् अत्र दोषाय न भवति। अतः यः पश्यति अत्र एतस्मिन् अर्थे सः लिखितवान् इति अत्र अङ्कान् यच्छन्ति एव। पूर्णतया दोषाय भवति चेदेव समर्थनमेव कर्तुं न शक्यते इति स्थितिः भवति चेत् तत्र अङ्काः न मिलन्ति। कारणं शिक्षकः अपि एषः ईदृशं लिखितवान् अस्ति, अत्र एतद् युज्यते वा अस्मिन् सन्दर्भे इति चिन्तयति। आम्, ईदृशमपि लेखितुं शक्नुमः इति चिन्तनं भवति चेत् अङ्कान् यच्छन्ति एव। अस्ति वा? धन्यवादः महोदय। उत्तमम्। विचार वदतु वदतु। एकमपि संख्यावाक्यमपि अस्ति न? एकं विशेषणम्। आम् आम् आम्,
विशेषणपूर्वपद बहुव्रीहि इति लिखतु। विशेषणपूर्वपद बहुव्रीहि। किन्तु तावत् अपेक्षां कुर्वन्ति वा न जाने, किन्तु भवान् एतेषां लेखितुम् इच्छति एकमेक अत्र विशेषणमेव, आतपत्रस्य विशेषणम् एकादपत्रम्। अन्य किमपि सन्देहः अस्ति वा? विचारमूढः तु बहु सुलभमेव। विचारे मूढः सप्तमी तत्पुरुषः। अत्र अर्थालङ्कारः इति किमपि नास्ति। अत्र सामान्यतया पश्यामः चेत् द्वितीयसर्गे उपजाति एव भवति, अधिकतया उपजाति। अन्तिमश्लोकः किमपि परिवर्तनं भवितुम् अर्हति, किन्तु सामान्यतया उपजाति भवति। अतः इन्द्रवज्र उपेन्द्रवज्र द्वयोः मिश्रणं भवति। अत्रापि पश्यामः चेत् एकादपत्रं ये अतः गुरुसंज्ञां प्राप्नोति दीर्घः इति कारणात् अतः इन्द्रवज्र। नवम वयः न ह्रस्वः अतः लघुसंज्ञा इति कारणात् अत्र द्वितीयपादः उपेन्द्रवज्र मध्ये अस्ति। अर्थम् अल्पस्य यद्यपि अकारः ह्रस्वः परे एक संयुक्त अक्षरम् अस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति। अतः आदिम अक्षरं गुरु इति कारणात् अत्र इन्द्रवज्र तृतीयपादे। चतुर्थपादे विचारमूढः वि ह्रस्वः अतः लघुसंज्ञा, अतः उपेन्द्रवज्र। इन्द्रवज्र उपेन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र मिश्रणं जातम् इति कारणात् उपजाति। अत्र किमपि सन्देहः वा? सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयम् अग्रिमश्लोकं प्रति गच्छामः। साक्षात् अग्रिमः श्लोकः। पूर्वस्मिन् श्लोके किञ्चित् उक्तवान् सिंहः, तस्य अनुवर्तनं करोति, अग्रे वदति। किं वदति इति वयं पश्यामः। अहं श्लोकं पठामि। भूतानुकम्पा नवचेदीयं गौः एका भवेत् स्वस्तिमती त्वदन्ते जीवन् पुनः शश्वत् उपप्लवेभ्यः प्रजानात् पिथेव पासि। पुनः एकवारं पठामि। भूतानुकम्पा तव चेदियं गौः एका भवेत् स्वस्तिमती त्वदन्ते जीवन् पुनः शश्वत् उपप्लवेभ्यः प्रजानात् पिथेव पासि। सन्धि विच्छेदं कुर्मः। भूतानुकम्पा समस्तपदं भूत अनुकम्पा तव चेत् इयं गौः एका भवेत् स्वस्तिमती त्वत् अन्ते जीवन् पुनः शश्वत् उपप्लवेभ्यः प्रजानाथ पिता इव पासि। अत्र भूतानुकम्पा भूत अनु अत्र सवर्ण दीर्घसन्धिः अस्ति। अनन्तरं चेत् इयम् अत्र तकारस्थाने दकारः जष्ट्वम्। अनन्तरम् इयं गौः अत्र अनुस्वारसन्धिः। भवेत् स्वस्तिमती अत्र किमपि सन्धिः नास्ति। त्वत् अन्ते त्वदन्ते अत्र जष्ट्वं सकारः दकारः भवति। जीवन् पुनः शश्वत् उपप्लवेभ्यः पुनः तत्र जष्ट्वम् अस्ति। प्रजानात् अत्र विसर्गस्य स्थाने उपद्मानीयः। अनन्तरं पिता इव पितेव अत्र गुणसन्धिः पासि। अस्तु, इदानीं किं वदति? अग्रे वदति किल? किं वदति? भवान् उक्तवान्
मम शरीरं स्वीकरोतु धेनुं त्यजतु इति। अतः अहम् अवगच्छामि भवतः बहु अनुकंपा अस्ति, बहु कंपैशनेट अस्ति भवान्। तस्य उपरि एतस्य धेनोः उपरि भवतः बहु अनुकंपा अस्ति, करुणा अस्ति इति अहं चिन्तयामि इति आरम्भे वदति। सिंहः वदति धेनोः उपरि भवतः बहु करुणा अस्ति, अस्ति चेत्, अस्ति इति अहं चिन्तयामि, अस्ति चेत् किं भवति? भवान् प्राणत्यागं करोति, शरीरत्यागं करोति चेत् भवान् मरणं प्राप्नोति एव। किं भवति तदनन्तरम्? एका धेनुः सस्यमती भवति। त्वदन्ते भवतः मरणात् परम् एका धेनुः रक्षिता भवति, तावदेव किल? भवान् तु इदानीं मृतः। तदनन्तरं फलित अंशः कः इत्युक्ते एका धेनुः रक्षिता भवति। किन्तु तस्य अपेक्षया भवतः मरणं न भवति चेत्, भवान् पुनः जीवति चेत् किं भवति? अत्र भवान् प्रजानाथः, प्रजानां नाथः, भवान् चक्रवर्ती। अनन्तरम् अत्र प्रजाः, भवतः रक्षणार्थम् अत्र प्रजाः सन्ति, तान् भवान् पिता इव पातुमर्हसि। अत्र पिब पान रक्षणे पालयति इत्यर्थे। भवान् पालयितुं शक्नोति, जनानां पालनं भवान् कर्तुं शक्नोति, कारणं भवान् महाराजः। अनन्तरं जनानां कष्टं, पप्लवेभ्यः कष्टात् कष्टं भवति, तेषां कलामिटी भवति, तस्मात् भवान् राजा इति कारणात् रक्षणं कर्तुं शक्नोति। तदपि शश्वत्, निरन्तरं बहुकालं भवान् यावत्पर्यन्तं प्रजानां जीवः भवति अथवा यावत्पर्यन्तं भवतः जीवः भवति तावत्पर्यन्तं भवान् रक्षणं कर्तुं समर्थः, कारणं भवान् चक्रवर्ती, सामान्यः न। अतः सिंहः वदति भवान् अनुकंपा कारणात् स्वस्य जीवनं नष्टं करोति चेत्, मह्यम् आहारार्थं ददाति चेत् केवलम् एका धेनुः रक्षिता भवति। किन्तु भवान् तादृशं न करोति चेत्, तन्निमित्तमेव अहं पूर्वमेव उक्तवान् भवान् विचारमूढः इति। भवान् तादृशं न करोति चेत् किं भवति इति पश्यामः चेत्, भवान् महाराजा इति कारणात् जनानां रक्षणं कर्तुं समर्थः भवति। अनन्तरं जनानां कष्टं भवति एव। उपप्लवेभ्यः प्रजाभ्यः, प्रजास्त्रीलिङ्गं वदामि, तत्र ये जनाः कष्टे भवन्ति तेषां निवारणं भवान् कर्तुं शक्नोति। तदपि एकवारम् इति न, शश्वत्, पुनः पुनः प्रतिवर्षं फ्लड् भवति चेत् प्रतिवर्षं निवारणं कर्तुं शक्नोति। अतः एव भवान् चिन्तयतु, अथवा भवतः अनुकम्पा अस्ति, सर्वम् उत्तममेव, अहं श्लाघयामि, किन्तु रिसल्ट्, एण्ड् रिसल्ट् पश्यतु इति सिंहः अत्र आर्ग्यू करोति। स्पष्टम्? अत्र किमपि सन्देहः अस्ति वा? अत्र अन्वयः पुस्तके दत्तमस्ति, तद् अहं पठामि। अन्वये वयम् अन्वयरचनां कृत्वा अन्वयं प्राप्नुमः। अत्र आरम्भे एव वयं पठामः ईदृशं भवति इति। तद् कथं साध्यं भवति इति तद् अन्वयरचना पद्धत्या साध्यं भवति। तव भूतानुकम्पा अस्ति चेत् त्वदन्ते इयम् एका गौः स्वस्तिमती भवेत्, प्रजानाथ जीवन् पुनः पिता इव प्रजाः उपप्लवेभ्यः शश्वत् पासि इति अन्वयः। अन्वयमध्ये अधिकतया वयं पदानि बहिस्तात् न आनयामः, केवलम् अध्याहृतम् अस्ति चेत् अध्याहृतं कुर्मः, अस्ति इति अध्याहृतः। नो चेत् श्लोके विद्यमानपदानाम् एव नूतनक्रमेण वाक्यक्रमेण वयं पुनः लिखामः। अनन्तरं यदा तात्पर्यं भवति तदा वयं किञ्चित् विस्तरेण व्याख्यानं कुर्मः।
अनन्तरम् अत्र प्रतिपदार्थ पदानां ज्ञानं विना अर्थज्ञानं विना वयं कथम् एतत् श्लोके कवि किं वर्णयितुम् इच्छति किं वक्तुम् इच्छति इति वयम् अवगच्छामः। अतः एकैकपदस्य अर्थज्ञानम् आवश्यकमेव। अस्तु, भूतानुकम्पा। अनुकम्पा इत्युक्ते करुणा, दया। भूतानां प्राणिनां प्राणि अनुकंपा इत्युक्ते दया करुणा। स्वस्तिमती स्वस्तिमत् प्रातिपदिकम्। स्वस्तिमती कुशलिनी सौभाग्यवती स्वस्तिमती भवति। का भवति? धेनुः भवति। स्वस्ति अस्याः अस्ति इति स्वस्तिमती, तद् मतु प्रत्ययः। स्वस्तिमती तद्धितः, तत् सर्वं वयं पठितवन्तः। मतु प्रत्ययः मत्, स्वस्तिमत् स्वस्तिमती। अत्र स्त्री प्रत्ययः स्वस्तिमत् प्रातिपदिकम्, अनन्तरं स्त्री प्रत्यय योजयित्वा स्वस्तिमती इति प्रातिपदिकम्। तदेव नदी प्रातिपदिकं नदी एव भवति प्रथमाविभक्ति एकवचनं। तादृशमेव स्वस्तिमती प्रातिपदिकं स्वस्तिमती एव भवति प्रथमाविभक्ति एकवचने। स्वस्ति इत्युक्ते क्षेमः, स्वस्तिः भवतु, आशीः, पुण्यं, ये सर्वं स्वस्ति। जीवन्, जीवन् पुनः एक जीव शत्वन्तमेव। जीवत् जीवन्, पठत् पठन्, गच्छत् गच्छन्। जीव धातुः शत्रुन्तं, जीवत् प्रातिपदिकं, शत्रु प्रत्ययः जीवत् इति प्रातिपदिकं मिलति, तदेव जीवन् प्रथमाविभक्ति पुल्लिङ्गे जीवन् इति प्रथमाविभक्ति एकवचनरूपम्। पुनः, पुनः इत्युक्ते अत्र पुनः एगैन् इति अर्थे अपि भवति। अत्र पुनः इति आन् दि अदर् हैण्ड् अत्र एक डिबेट् करोति किल सिंहः। अत्र भवतः मरणं भवति चेत् एका धेनुः रक्षिता भवति, आन् दि अदर् हैण्ड् नो चेत् प्रजानां रक्षणं भवति। अतः अत्र पुनः पुनः अपि बहु अर्थः भवति। अत्र पुनः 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 इति अर्थे अपि पुनः भवति, अगेन् एण्ड् अगेन्। अत्र पुनः इत्युक्ते आन् दि अदर् हैण्ड् इति अर्थे, अपि तु इति अर्थे अपि भवति। पासि रक्षसि, पा धातुः, पा रक्षणे, पा पाने इति अर्थः भवति, तदेव पिबति इति भवति, तदेव धातुः पा एव। अनन्तरम् अत्र धातुः पा एव, तद् पा रक्षणे, पालयति, पाति सर्वं भवति। लट् मध्यमपुरुषे एकवचनं। प्रजाः जनाः, उपप्लवेभ्यः आपद्भ्यः विघ्नेभ्यः कलामिटीस्। अनन्तरम् अब्स्टकल्स् इति अपि भवति। शश्वत् शिरकालं, निरन्तरं, बहुकालम् इति अर्थे भवितुमर्हति। शाश्वतम् इति तद्धितः, तद् शश्वत् बहुकालम् इति अर्थे। अस्तु, अत्र किमपि सन्देहः अस्ति वा? अत्र तात्पर्यं पुस्तके दत्तमस्ति, अहं पठामि। हे राजन्, यदि त्वं भूतदयां प्रदर्श्य धेनुं रक्षितुं प्रयत्नं करोषि तर्हि सः प्रयत्नः अपि युक्तिहीनः। यदि त्वम् आत्मनः जीवं दत्त्वा धेनुं रक्षसि तर्हि तव मरणानन्तरम् इयम् एका गौः क्षेमेन जीवति। यदि त्वं जीवसि तर्हि अनेकाः प्रजाः रक्षसि। स्वकीय प्राणैः एकस्याः धेनोः रक्षणम् उचितम् उत जीवता त्वया कोटिशः जनानां रक्षणम् उचितम्? अत्र युक्तं किं त्वमेव चिन्तय इति अत्र तात्पर्यम्। अत्र किमपि सन्देहः अस्ति वा? सन्देह किमपि एक पदविषये अर्थ अवगमनं नास्ति चेत् पृच्छतु।
अग्रे वयम् अन्वयरचनां कुर्मः। अत्र अस्ति, अत्र एक सब क्लास अस्ति। सामान्यतया अथ इति भवति। अथ एक कनेक्टिंग, पूर्वस्मिन् श्लोके किम् उक्तं तद् अग्रे नयति इति अर्थे अथ इति भवति। अत्र कदाचित् एक पूर्ण फ्रेस् भवति। अत्र भूतानुकंपा तव चेत् एक फ्रेस्, तदपि पूर्वं यत् उक्तं तत्र एक कंटिन्यूटी अस्ति, अतः तद् आरम्भे भवति। अत्र एक अस्ति इति क्रियापदं नास्ति, अतः वयं लिखामः अद्याहारः अस्ति चेत्। चेत् अस्ति किल, अस्ति चेत्। का अस्ति चेत् ஜி கிரியாபதம் எங்கெல்லாம் இல்லையோ அங்க அஸ்திங்கிறத மட்டும்தான் எல்லா இடத்துலயும் சேர்க்கிறோம்ல, வேற எந்த வர்பும் சேர்க்கறது இல்லை இல்ல? वेरे सारमा अन्य क्रियापदं मिलति एव। भवति अस्ति तादृश क्रियापदम् अत्र श्लोके स्वयम् अर्थं बोधयति इति कारणात् अत्र कविः त्यजति। अन्य गच्छति खादति सर्वम् अध्याहृतं कदाचित् कष्टाय भवति। अतः अध्याहृतं सर्वदा ईदृशमेव भवितव्यम् इति न, यत् स्वयं स्फुरति अत्र दृष्ट्वा एव वयम् एतद् अध्याहृतं कर्तुं शक्नुमः इति स्थितिः। धन्यवादः। सर्वदा अस्ति इति न चिन्तयतु। अध्याहृतम् इत्युक्ते अस्ति भवति इति न। अध्याहृतम् इत्युक्ते अत्र श्लोके न उक्तं, किन्तु we can fill it up. We can fill it up. अस्ति भवति तादृशं सामान्यतया भवति। कारणम् अस्ति इति पदं कविः न लिखति, भवति इति पदं कविः न लिखति। तत् सर्वं सामान्यतया अध्याहृतमेव भवति। कदाचित् लिखति। பாசி क्रियापदम् இல்லையா மகோதயா? பாசி பாசி पाति क्रियापदं पासि। अत्र वाक्यद्वयम् अस्ति। अत्र केवलं वाक्यत्रयमपि वक्तुं शक्नुमः। अस्ति इति अध्याहरणं कृत्वा अनुकंपा अस्ति चेत् इति एकवाक्यं भवति। अनन्तरम् अत्र एका भगिनी स्वस्तिमती भवति इति एकवाक्यं भवति। अनन्तरं जनानां रक्षणं भवति इति एकवाक्यं भवति। अत्र अस्मिन् श्लोके केवलम् एकवाक्यम् इति नास्ति। अतः एक पासी अग्रे वयं पश्यामः, तदपि पासी एक क्रियापदमेव। किन्तु किं करणीयं, यदा वयम् अन्वयरचनां कुर्मः तदा अत्र यत् सम्बोधनमस्ति चेत् तदपि अग्रे गच्छति। प्रजानाथ एक सम्बोधनं, प्रजानाथ हे प्रजानाथ, तद् आरम्भे करणीयम्। अनन्तरम् अत्र ईदृशम् एक लिङ्किङ्ग् पिन् अस्ति। भूतानुकम्पा अस्ति चेत् अथ तादृशं किमपि एक पूर्वश्लोकतः अनुवर्तनम् अस्ति चेत् तदपि आरम्भे भवितव्यम्। अत्र पूर्वश्लोकतः एक अनुवर्तनं भवति अत्र। अतः भवान् उक्तवान् किल सर्वं मम शरीरं त्यजामि, धेनोः रक्षणं करोतु इति। अतः अहं चिन्तयामि भवतः अनुकम्पा अस्ति एतस्याः धेनोः उपरि इति। अतः तादृशम् अस्ति चेत् अपि भवतः चिन्तनं विचारमूढचिन्तनम् इति एषः आर्ग्यू करोति सिंहः। स्पष्टं वा? आं भगवती, धन्यवादः। अस्तु अस्तु। अत्र अस्ति चेत्, चेत् अस्ति, अतः केवलं चेत् न, अस्ति चेत्। का अस्ति चेत्? भूतानुकम्पा अस्ति चेत्। इदानीं कस्य भूतानुकम्पा? तव, भवतः, तव भूतानुकम्पा। अत्र क्रियापदं भवेत् अस्ति। भवेत् इति विधिलिङ्गे भवेत्। का भवेत्? गौः भवेत्। कीदृशी गौः? इयं गौः, एषा गौः। पुनः कीदृशी? एका। अत्र एका धेनुः एव अस्ति। एका। कीदृशी भवेत्? स्वस्तिमती भवेत्, सा रक्षिता भवेत्। कदा भवेत्? त्वदन्ते, भवतः मरणात् परं। कदा भवेत्? त्वदन्ते इत्युक्ते भवतः अन्ते, भवतः अन्त इत्युक्ते जीवनस्य अन्ते, मरणात् परम् इति अर्थे भवति। अनन्तरं प्रजानाथ सम्बोधनं, पासि रक्षसि।
क्रियापदं कः अत्र त्वम् अध्याहृतं पासि इत्युक्ते त्वम् एव भवितुमर्हति अतः त्वं पासि कीदृशः त्वं जीवन् भवान् मरणं प्राप्नोति चेत् किं कर्तुं शक्नोति किमपि कर्तुं अतः जीवन् काः पासि प्रजाः पासि प्रजा स्त्रीलिङ्गपदम् इति कारणात् आकारान्त अतः द्वितीय बहुवचने अपि प्रजाः एव प्रजाः कः इव पासि पिता इव पासि कदा पासि शश्वत् निरन्तरं चिरकालं केभ्यः पासि उपप्लवेभ्यः पासि कष्टेभ्यः पासि भवान् पिता इव जनानां रक्षणं करोति तेषां कष्टेभ्यः निरन्तरं रक्षणं करोति इति अर्थः अत्र किमपि सन्देहः अस्ति वा अत्र वाक्यत्रयम् अस्ति अहम् अङ्गीकरोमि अस्याः धेनोः उपरि भवतः अनुकम्पा अस्ति चेदपि किं भवति एका धेनुः भवतः मरणात् परं स्वस्तिमती भवति रक्षिता भवति अनन्तरं सः वदति किन्तु पुनः इत्युक्ते किन्तु इति अर्थे अत्र पुनः इति पदं किन्तु भवान् जीवति चेत् जीवन् पुनः किं भवति ए प्रजानाथ भवान् पिता इव प्रजाः पासि कस्मात् पासि केभ्यः पासि उपप्लवेभ्यः पासि तदपि शश्वत् निरन्तरं पासि इति सिंह अत्र प्रत्युत्तरं वदति स्पष्टं वा अस्तु इदानीं पदविश्लेषणं कुर्मः भूतानुकम्पा अनुकम्पा स्त्रीलिङ्गपदम् आकारान्त स्त्रीलिङ्गपदं प्रथमा विभक्ति एकवचनम् अनन्तरं तव युष्मद् शब्दः दकारान्तः युष्मद् शब्दः त्रिषु लिङ्गेषु समानः षष्ठी विभक्ति एकवचनं चेत् अव्ययम् यम् इदं शब्दः मकारान्तः इदं शब्दः स्त्रीलिङ्गः प्रथमा विभक्ति एकवचनम् अनन्तरं गौः ओकारान्तः गो शब्दः स्त्रीलिङ्गः प्रथमा विभक्ति एकवचनं गौः पुल्लिङ्गे अपि गौः स्त्रीलिङ्गे अपि गौः नन्दी अपि गौः एव किन्तु अत्र तु धेनुः नन्दिनी इति कारणात् स्त्रीलिङ्गपदम् अनन्तरम् एका आकारान्त स्त्रीलिङ्गे एका शब्दः प्रथमा विभक्ति एकवचनं भवेत् विधिलिङ्ग संभावनार्थे विधिलिङ्ग भूधातोः प्रथम पुरुष एकवचनं भवेत् इति रूपम् स्वस्तिमती ईकारान्तः स्त्रीलिङ्ग स्वस्तिमती शब्दः प्रथमा विभक्ति एकवचनं स्वस्तिमत् प्लस् नीप् ई योजयित्वा स्वस्तिमती इति प्रातिपदिकं तदेव प्रथमा विभक्ति एकवचने स्वस्तिमती नदी नदी तादृशम् अनन्तरं त्वदन्ते समस्तपदं त्वदन्त अकारान्तः नपुंसकलिङ्गः त्वदन्त शब्दः सप्तमी एकवचनम् अन्ते त्वदन्तं त्वदन्ते जीवन् शब्दपदं जीवत् प्रातिपदिकं तकारान्तः जीवत् शब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनं पुनः अव्ययम् शश्वत् अव्ययम् उपप्लवेभ्यः उपप्लव शब्दः अकारान्तः पुल्लिङ्गः उपप्लव शब्दः पंचमी विभक्ति बहुवचनं प्रजाः प्रजा शब्द आकारान्तः स्त्रीलिङ्ग प्रजा शब्दः प्रथमा विभक्ति बहुवचनं
प्रजानाथ संबोधनम प्रथमा विभक्ति संबोधन प्रथमा अकारांत पुल्लिंग प्रजानाथ शब्द प्रथमा संबोधन प्रथमा एकवचनम अनन्तरं पिता पितृ प्रातिपदिकम ऋकारांत पितृ शब्दः पुल्लिंगः प्रथमा विभक्ति एकवचनम इव अव्ययम पासि पा धातुः लट् लकारः वर्तमानकाले मध्यमपुरुष एकवचनम् अत्र किमपि सन्देहः अस्ति वा सन्देहः नास्ति चेत् अत्र समासं पठामः भूतानुकंपा भूतेषु अनुकंपा सप्तमी तत्पुरुषः अथवा भूतानाम् अनुकंपा षष्ठी तत्पुरुषः द्वयमपि शुद्धम् अनन्तरं त्वदन्ते तव अन्तः त्वदन्तः त्वदन्तः तस्मिन् त्वदन्ते षष्ठी तत्पुरुषः तव अन्तं त्वदन्तं तस्मिन् अत्र पुस्तके दत्तमस्ति तादृशमपि लिखतु अथवा तव अन्तः त्वदन्तः तव त्वदन्तः तस्मिन् त्वदन्ते षष्ठी तत्पुरुष एव अनन्तरं प्रजानाथ प्रजानां नाथः प्रजानाथः षष्ठी तत्पुरुषः प्रजानाथः कमा तस्य संबोधनं ये संबोधनम् इति कथं वयं सूचयामः ईशं कमा कृत्वा सूचनीयं प्रजानाथः कमा तस्य संबोधनं प्रजानाथ अत्र पुस्तके प्रजानाथ न दत्तमस्ति किमर्थम् अहं न जाने किन्तु तदपि समस्तपदमेव प्रजानाथ अपि समस्तपदमेव प्रजा इति एकं प्रातिपदिकम् अस्ति नाथ इति एकं प्रातिपदिकम् अस्ति अत्र किमपि सन्देहः अस्ति वा अत्र विशेष अलङ्कारः इति किमपि अत्र विशेष अलङ्कारः इति चेत् सामान्यतया शब्द अलङ्कारः सामान्यतया भवति एव किन्तु अर्थ अलङ्कारः इति किमपि नास्ति अत्र अनन्तरं वृत्तं तु उपजाति एव सामान्यतया उपजाति भवति तत्र श्लोकं पश्यामः चेत् आरम्भे भूतानुकंपा भू दीर्घः इति कारणात् गुरुसंज्ञां प्राप्नोति अतः इन्द्रवज्रा गौः एका ये दीर्घ इति कारणात् गुरुसंज्ञां प्राप्नोति अतः इन्द्रवज्रा प्रथम पादः अपि इन्द्रवज्रा द्वितीय पादः अपि इन्द्रवज्रा अनन्तरं जीवन् पुनः दीर्घ इति कारणात् पुनः गुरुसंज्ञां प्राप्नोति इति कारणात् इन्द्रवज्रा प्रजाः अत्र प्र यद्यपि समस्तपदं प्र आ एव अस्ति पूर्वं यत् अस्ति तद् अत्र द्रष्टव्यं न ह्रस्व स्वरात् परे संयुक्ताक्षरं भवति चेत् गुरुसंज्ञां प्राप्नोति ह्रस्व अक्षरात् पूर्वम् अस्ति चेत् अत्र किमपि तस्य प्रभावः न भवति अतः यद्यपि प्र एक संयुक्ताक्षरं आ एव तिष्ठति प्र आ लघु अनन्तरं जाः अत्र किमपि संयुक्ताक्षरं नास्ति इति कारणात् तद् प्र लघुसंज्ञां प्राप्नोति इति कारणात् उपेन्द्रवज्रा अतः इन्द्रवज्रा उपेन्द्रवज्रा इति मिश्रणं भवति इति कारणात् उपजातिवृत्तम् अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयं समापयामः शान्तिमन्त्रं वदामः वा महोदय अहं वदामि वदतु भगिनि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु
मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः।